अथैकचत्वारिंशः सर्गः। आज्ञप्तो रावणेनेत्थम् प्रतिकूलम् च राजवत् अब्रवीत् परुषम् वाक्यम् निःशङ्को राक्षसाधिपम्। केनायमुपदिष्टस्ते विनाशः पापकर्मणा सपुत्रस्य स राज्यस्य सामात्यस्य निशाचर। कस्त्वया सुखिना राजन्नाभिनन्दति पापकृत् केनेदमुपदिष्टम् ते मृत्युद्वारमुपायतः। शत्रवस्तव सुव्यक्तम् हीनवीर्या निशाचर इच्छन्ति त्वाम् विनश्यन्तमुपरुद्धम् बलीयसा। केनेदमुपदिष्टम् ते क्षुद्रेणाहितबुद्धिना यस्त्वामिच्छति नश्यन्तम् स्वकृतेन निशाचर। वध्याः खलु न वध्यन्ते सचिवास्तव रावण ये त्वामुत्पथमारूढम् न निगृह्णन्ति सर्वशः। अमात्यैः कामवृत्तो हि राजा कापथमाश्रितः निग्राह्यः सर्वथा सद्भिः स निग्राह्यो न गृह्यसे। धर्ममर्थम् च कामम् च यशश्च जयताम्बर स्वामिप्रसादात् सचिवाः प्राप्नुवन्ति निशाचर। विपर्यये तु तत्सर्वम् व्यर्थम् भवति रावण व्यसनम् स्वामि वैगुण्यात् प्राप्नुवन्तीतरे जनाः। राजमूलो हि धर्मश्च यशश्च जयताम्बर तस्मात् सर्वाः स्वस्थासु रक्षितव्या नराधिपाः। राज्यम् पालयितुम् शक्यम् न तीक्ष्णेन निशाचर न चातिप्रतिकूलेन नाविनीतेन राक्षसा। ये तीक्ष्णमन्त्राः सचिवा भुज्यन्ते सहतेन वै विषमेषु रथाः शीघ्रम् मन्दसारथयो यथा। बहवः साधवो लोके युक्तधर्ममनुष्ठिताः परेषामपराधेन विनष्टाः सपरिच्छदाः। स्वामिना प्रतिकूलेन प्रजास्तीक्ष्णेन रावण रक्ष्यमाणा न वर्धन्ते मेषा गोमायुना यथा। अवश्यम् विनशिष्यन्ति सर्वे रावणराक्षसाः येषाम् त्वम् कर्कशो राजा दुर्बुद्धिरजितेन्द्रियः। तदिदम् काकतालीयम् घोरमासादितम् मया अत्र त्वम् शोचनीयोऽसि ससैन्यो विनशिष्यसि। माम् निहत्य तु रामोऽसावचिरात् त्वाम् वधिष्यति। अनेन कृतकृत्योऽस्मि म्रिये चाप्यरिणा हतः दर्शनादेव रामस्य हतम् मामवधारय। आत्मानम् च हतम् विद्धि हृत्वा सीताम् सबान्धवम् आनयिष्यसि चेत् सीतामाश्रमात् सहितो मया। नैव त्वमपि नाहम् वै नैव लङ्का न राक्षसाः निवार्यमाणस्तु मया हितैषिणा न मृष्यसे वाक्यमिदम् निशाचर। परेतकल्पा हि गतायुषो नराहितम् न गृह्णन्ति सुहृद्भिरीरितम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 41 सर्गः।